व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्य इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः यथा जानन्ति यत् महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य प्रथमानिकस्य व्याख्यानं चलति। तत्र स्त्रियाम् इति सूत्रस्य व्याख्यानं प्रचलन् वर्तते। अत्र एतस् विषये विचारः चलति यत् शब्दानां यत् लिङ्गं वर्तते तल्लिङ्गं कथं ज्ञातं स्यात्। यतो हि बाह्य प्रसिद्धं यल्लिङ्गं तत् शब्देषु नोपलभ्यते। अत्र अनेकानि तत्र समाधानानि यद्यपि दत्तानि वर्तन्ते तथापि तत्समाधानं तादृशं तर्कसंगतं न प्रतीयते इति कृत्वा अत्र विचारः भाष्यकारस्य चलति। यथा अत्र प्रश्नः भवति केन एतत् अवसीयते खट्वा वृक्षयोः सल्लिङ्गं नोपलभ्यते इति। अर्थात् एतस्य निश्चयः कथं भवति यत् खट्वा इत्यत्र वृक्षः इत्यत्र यद्यपि लिङ्गं विद्यमानं वर्तते तथापि न उपलभ्यते इत्यस्मिन् विषये उच्यते तयोः तत्कृतं दृष्ट्वा। अर्थात् खट्वा इत्यत्र वृक्षः इत्यत्र यः खट्वा इति शब्दः वृक्षः इति शब्दः स्वीकृतः वर्तते तं स्वीकृतं शब्दं दृष्ट्वा वयम् इत्थं जानीमः यत् खट्वा शब्दः स्त्रीलिङ्गः वृक्षः शब्दः पुल्लिङ्गः। अत्र पश्यामः कथं पश्यामः पुंस्कृतं शब्दं दृष्ट्वा पुमान् इति स्त्रीकृतं शब्दं दृष्ट्वा स्त्रीत्यवसीयते पुंस्कृतं शब्दं दृष्ट्वा पुमान् इत्यवसीयते। किं तावत् कार्यं यत् तत्र स्त्रीकृतं शब्दं दृष्ट्वा स्त्रीत्यवसीयते। स्त्रीकृतं तत्र वर्तते यथा अत्र खट्व इति शब्दः टाप् सति खट्वा इति भवति। स्त्रियाम् अत्र टाप् प्रत्ययः विहितः भवति अजातष्टाप् इति सूत्रेण स्त्रीद्यते अत्र टाप् भवति। तेन खट्वा इति शब्दं दृष्ट्वा वयं जानीमः अयं शब्दः स्त्रीलिङ्गः। एवं पुंस्कृतं शब्दं दृष्ट्वा पुमान् इति निश्चिनुमः। तत्रापि तादृशं कार्यं दृश्यते। तत्र टाप् नास्ति विसर्गस्य दृश्यते वृक्षः इति एव रूपेण। तेन जानीमः अयं शब्दः पुल्लिङ्गः वर्तते स्त्रीलिङ्गः नास्ति तत्र टावादिकार्यं न वर्तते। तो पुंस्कृतं शब्दं दृष्ट्वा पुमान् इति निश्चिनुमः। एवं रूपेण एतस्य ज्ञानं भवति। अत्र कैयटः व्याख्याति सताम् अस्ताम् असतां च अनुपलम्भात् खट्वादि सर्वदा लिङ्गानुपलम्भात् सदा सदसत्व विषयः सन्देहः इति प्रश्नः
इतरतः सद्भावेन अनुमानम तयोस्तु स्त्री पुंस कार्यम टापनत्वादिकं दृष्ट्वा कारणभूत लिंगानुमानम क्रियते इति कहा कथयति। लिंगानुमानम लिंगस्य अनुमानम तत्र भवति चेत अत्र स्त्रीत्वं न स्यात् टाप कार्यम न स्यात् चेत अत्र पुंस्त्वं न स्यात् तस्मात् शशोनः पुंसि अत्र नकार विधानम वृक्षान् इत्यादि न भवेत्। अनेन ज्ञायते यत् अयं वृक्ष शब्दः पुल्लिंगः अतएव अत्र नत्वं भवति। अयं खट्व शब्दः स्त्रीलिंगः अतएव अत्र टाप् भवति। अनेन ज्ञायते स्त्री सत्तानुमानेन जायते न तद्बाधक ज्ञानमपि कदाचित् व्यवहार पर्यन्तं मृग तृष्णा जलादेश उत्तर कालम बाधा बाधनिश्चय अतो न तद्वद आरोपेण असतः भानम अर्थात अनुमानेन तस्य निश्चय भवति। यथा धूम दृष्ट्वा पर्वते अविच्छिन्नां धूमरेखां दृष्ट्वा यतो हि पर्वतः अयं धूमान् अतो वन्यमान् इति रूपेण तत्र अनुमानं भवति। तद्वत् तत्रापि अत्र खट्वादि शब्दे टावादि कार्यं दृष्ट्वा अत्र अनुमानं भवति यत् अयं खट्वा शब्दः स्त्रीलिंगः टावादि कार्य सत्वात् यत् टावादि कार्यं तत्र तत्र स्त्रीलिंगम् एवमेव अयं वृक्ष शब्दः पुल्लिंगः नत्व विधान दर्शनात् यत्र तन्नत्व विधान दर्शनम तत्र तत्र पुल्लिंगत्वं तस्मात् सोनः पुंसि इति सूत्र विधानात् एवं रूपेण अनुमानेन तथा ज्ञानं भवति यत् अयं शब्दः पुल्लिंगः अयं शब्दः स्त्रीलिंगः एवं रूपेण अनुमानेन ज्ञानं भवति। अपरम तत्र तर्कं ददाति भाष्यकारः यथाकाशेन ज्योतिषः तद यथा आकाशम दृष्ट्वा ज्योतिरत्र इति गम्यते ज्योतिर्निमित्तं हि आकाशम यथा आकाशम आकाशेन यथा आकाशेन ज्योतिषः एतेषां ज्ञानं भवति। यथा आकाशम दृष्ट्वा ज्योतिः अत्र गम्यते। यथा अत्र आकाशेन आकाशेन अर्थात आकाशतः आकाशम अर्थात प्रकाशः आलोकः आकाशतः इत्याकाशम आकाशते इति आकाशम आकाशः इति आलोकः अत्र आकाश शब्दः प्रकाशवाचकः वर्तते इति कैयटः व्याख्याते। आकाशते प्रकाशते इति आकाशम प्रकाशम प्रकाशः आलोकः तेन यथा मेघान्तरितं ज्योतिः अनुमीयते तथा लिंगम इति। यथा अत्र दिनेपि यदा मेघाच्छन्नम् आकाशं भवति तत्र यः प्रकाशः तेन प्रकाशेन ज्ञायते यत् सूर्यस्य स्थितिर्वर्तते यथा आकाशेन ज्योतिषः। अग्रे तत्र एतस्मिन् विषये आक्षेपः भवति अन्योन संश्रयं त्वेतत् अन्येन संश्रयं तु एतत् भवति। कथं स्वीकृतः शब्द स्त्रीकृतः शब्दः स्त्रीकृतं स्त्रीकृतः शब्दः शब्दकृतं च स्त्रीत्वं यदा शब्दः स्त्रीलिङ्गः स्यात् तदा तत्र टावादि कार्यं भवेत् तदा खट्वा इति गौरी इति एतानि रूपाणि स्युः। यदा शब्दः स्त्रीलिङ्गः स्यात् यदा यदा टावादि कार्यं स्यात् तदा सः शब्दः स्त्रीलिङ्गः स्यात् यदा सः स्त्रीलिङ्गः स्यात् तदा टावादि कार्यं स्यात्। तो स्वीकृतः शब्दः स्त्रीकृतः शब्दः शब्दकृतं स्त्रीत्वम् अत्र एवं रूपेण तत्र अनुन्याश्रयः भवति। तो अनुन्याश्रये सति तत्र कार्यं न सिद्ध्येत् एतदेतराश्रयं भवति इतरेतराश्रयाणि च न प्रकल्पन्ते यत्र यत्र अन्योन्याश्रयदोषः वर्तते तत्र ते शब्दाः तं स्वं कार्यं न प्राप्नुवन्ति इति नियमः। तर्हि कथम् एतस्य
ज्ञानं भवितुमर्हति। एतस्मिन् विषये कैयटः व्याख्याति ज्योतिः प्रकाशयोः प्रत्यक्षेण कार्यकारणभाव अवगमात् भौतकार्येण कारणानुमानम्। यतो हि अत्र आकाशस्यापि दर्शनं भवति, प्रकाशस्यापि दर्शनं भवति, ज्योतेः अपि दर्शनं भवति। अतः ज्योतिः प्रकाशयोः प्रत्यक्षेण कार्यकारणभावस्य ज्ञानसम्भवात् तत्र कार्येण कारणस्य अनुमानं तथा कर्तुं शक्यते। किन्तु खट्वादिषु तथा न। खट्वादिषु लिंगस्य कदाचिदपि अग्रहणात् कदापि ग्रहणं न भवति। तो अनया रीत्या तेन कस्यचित् कार्यकारणभावस्य यद् ग्रहणं भवता क्रियते तत्र लिंगस्य अवगमात् शब्दप्रयोगः शप्रयोगलिंगावगतिः इति रीतिरूपेण तत्र तु अन्योन्याश्रयदोषः स्यादेव। तर्हि कथं ज्ञातुं शक्यते अत्र यत् अयं शब्दः स्त्रीलिंगः अयं शब्दः नपुंसकलिंगः एवं रूपेण ज्ञानमेव न भवति। अन्योन्याश्रयदोषः तथा सत्त्वात् उच्यते प्रत्यक्षेण विरुध्यते। प्रत्यक्ष खल्वपि स विरुध्यते, अर्थात अन्योन्याश्रयदोषः अपि वर्तते, प्रत्यक्षेण तस्य बाधा अपि दृश्यते। भवता कथितं तत्र बाधा नास्ति, किन्तु अत्र बाधा अपि वर्तते। प्रत्यक्षेण खल्वपि स विरुध्यते। स यः आह खट्वावृक्षयोः स लिंगं नोपलभ्यते इति तत्र स्वेन्द्रिय विरोधः कृतः भवति। प्रत्यक्षेण खल्वस्य विरुद्धते। स यः आह खट्वावृक्षयोः तत्र विद्यमानमपि लिंगं न उपलभ्यते इति तत्र स्व इंद्रिय विरोधः कृतो भवति। स्वस्य इंद्रियेणैव विरोधः भवति। कथं भवति? न च नाम स्वेन्द्रिय विरोधिना भवितव्यम्, अर्थात् स्वकीयेन इंद्रियेण तस्य विरोधः न भवतु, किन्तु अत्र भवति। कथं भवति इत्यस्मिन् विषये कैयटः वदति लिंगस्वरूप विविक्त खट्वादि वस्तु विषयेण प्रत्यक्षेण लिंगभाव निश्चयकारिणा विरुध्यते। यतो यदा वयं खट्वां पश्यामः, वृक्षं वा पश्यामः, तत्र तादृशलिंगस्वरूपं तत्र प्रत्यक्षेण तथा न ज्ञायते। तत्र अत्र निस्त्रीलिंग बोधक चिह्नाभावः इति निश्चयः भवति। तेन निश्चयेन अत्र खट्वा शब्दः स्त्रीलिंगः इति यद् ज्ञानं तस्य विरोधः भवति। लिंगाभाव निश्चयकारिणा तत्र प्रत्यक्षेण तस्य विरोधः भवति। इंद्रिय दौर्बल्यम् अनुपलब्धि कारणं प्रमाणान्तरावसित वस्तु विषयमेव अभिधातुं शक्यते। दौर्बल्यम्, इंद्रिय दौर्बल्यम्, इंद्रिय दौर्बल्यं स्यात् तथापि वस्तु ज्ञानं न भवितुमर्हति। अनुपलब्धि कारणम्, इंद्रिय दौर्बल्यम् अनुपलब्धि कारणम्। इंद्रिय दौर्बल्यं ते तस्य वस्तुनः ज्ञानं न भवति, तस्य अनुपलब्धिर्जायते। प्रमाणान्तरावसित वस्तु विषयमेव अभिधातुं शक्यते। तो अन्य प्रमाणेन निश्चितं यद् वस्तु तस्यैव ज्ञानं तथा कर्तुं शक्यते। अत्र तथा नास्ति, अतः एतद् वस्तु तत्र नास्ति इत्येव निश्चेतव्यम् इत्यपि अयं विरोधः अपि तादृशः तत्र आपद्यते। अन्यत् अपि दूषणं वर्तते। तटे च सर्वलिंगानि दृष्ट्वा कोऽध्यवसास्यति। भवतु नाम यत्र एकमेव लिंगं तत्र कदाचित् तत्र तथा निश्चयः स्यादपि, किन्तु पश्यतु तावत् कश्चन शब्दः तत्र द्विलिंगकः, कश्चन त्रिलिंगकः, यः एकलिंगकः एव शब्दः वर्तते तत्र तु कथञ्चित् तथा ज्ञातुं शक्यते। यस्तु त्रिलिंगकः यथा तट शब्दः, तटे च सर्वलिंगानि दृष्ट्वा कः अध्यवस्यति। तटे च खल्वपि सर्वाणि लिंगानि दृश्यन्ते। यथा तटः इति अपि प्रयोगः भवति, तटी इति प्रयोगः भवति, तटम् इति प्रयोगः। तो कस्तत् अध्यवासितुम् अर्हति। इयं स्त्री, अयं पुमान्, इदं नपुंसकः, एतस्य ज्ञानं कथं, एतस्य निश्चयः कथं भवितुमर्हति इति अतीव कठिनं कार्यं वर्तते लिंगस्य निश्चयनम्। अत्र
कैयटः वदति लिङ्गशब्देन तत्कार्याणि अभिधीयन्ते एकस्मिन् द्रव्ये विरोधाः सर्वलिङ्गाः सम्भवाः। लिङ्गशब्देन तत्र कार्याणि अभिधीयन्ते। यदात्र तट् शब्दे यदा द्वितीया बहुवचने नत्वं दृश्यते तदा वयं जानीमः यत् तट् शब्दः पुल्लिङ्गः तटान् इति अवलोक्य। एवमेव तट् शब्दे यदा घी प्रत्ययं पश्यामः तदा तटि इत्यादौ तदा अयं शब्दः स्त्रीलिङ्गः इति पश्यामः। एवमेव यदा तत्र मकारान्तं दृष्ट्वा तटम् इति एवं रूपेण तत्र दृष्ट्वा तथा निश्चिनुमः यत् अयं शब्दः नपुंसकलिङ्गः। एवं लिङ्गशब्दे तत्र कार्याणि विधीयन्ते एकस्मिन् द्रव्ये विरोधात् तदेकत् एकस्मिन् द्रव्ये द्वयोः तत्र विरोधः भवति। अयं शब्दः पुल्लिङ्गोऽपि स्यात् स्त्रीलिङ्गः इति कथं भवितुमर्हति। तो विरोधात् सर्वलिङ्ग असम्भवः स्त्रीपुंसद्भावे च नपुंसकत्वं न स्यात्। स्त्रीपुंसद्भावे तत् नपुंसकत्वमपि न स्यात्। तदभावे नपुंसकम् इति एतत् नियमः वर्तते। अयं नियमः अस्ति एवं भूतः। तस्मान्न वैयाकरणैः शक्यं लौकिकं लिंगम स्थातुम् अवश्यं च कश्चित् स्वकृतान्तः आस्थेयः कोऽसौ सुकृतान्तः। अनेन ज्ञायते यत् एते लौकिकाः लिंगाः ये पूर्वं कथिताः सन्ति तेषां कथञ्चित् ज्ञानाय प्रयत्नोऽपि तर्कोऽपि विहितः। तथापि तादृशः लौकिकः लिंग विशेषः अत्र न वक्तुं शक्यते वैयाकरणैः। तस्मात् न वैयाकरणैः शक्यं लौकिकं लिंगम् आस्थातुं। लौकिकं लिंगम् स्थातुं वैयाकरणैः तत्र न शक्यं वर्तते। तर्हि किं करणीयम्? अवश्यं च कश्चित् स्वकृतान्तः आस्थेयः। स्वकृतान्तः स्वसिद्धान्तः। वैयाकरणैः स्वकीयः अपरः सिद्धान्तः यः तत्र तर्कसङ्गतः स्यात् सर्वैः स्वीकृतोऽपि स्यात् अथ च तत्र शब्देषु सह लिङ्गः सम्भवः स्यात्। तो एव स लिङ्गविशेषः सम्भवः स्यात्। अवश्यं स्वकृतान्तः आस्थेयः। तर्हि प्रश्नः भवति कः असौ स्वकृतान्तः? स्वसिद्धान्तः कः? अत्र एतद्विषये तावत् कैयटस्यापि किञ्चित् कथनं वर्तते, नागेशस्यापि कथनं वर्तते। तत्र कैयटः स्वकृतान्तः स्वसिद्धान्तः स्त्री पुमान् इति रूढिपरिहारेण क्रियाशब्दत्वम् आश्रयणीयम्। अर्थात् स्त्री शब्दः पुमान् शब्दः नपुंसक शब्दः एते क्रियाशब्दः क्रियाशब्दत्वं तत्र आश्रयणीयम्। एतस्मिन् विषये तत्र भाष्ये तस्मात् न वैयाकरणैः शक्यं लौकिकं लिंगम् आस्थातुम् इति प्रतीकमादाय नागेशः कथयति सल्लिंगं नोपलभ्यते इति वक्तुम् अशक्यं प्रत्यक्ष विरोधात् तटादिश विरोधात् च नापि असत् उपलभ्यत इत्यपि सत्तेन प्रतीति विरोधात् कदाचिदपि बाधा ननुभवाच्च अनुमानेन सत्त्वनिश्चयात्। अर्थात लिंगम अस्ति किन्तु न उपलभ्यते इति नपि वक्तुं शक्यते। प्रत्यक्षेण तस्य विरोधः भवति। अपि च तटादिषु त्रिषु त्रयाणामपि लिंगानां प्रतीतेः सत्त्वात् तत्र विरोधः स्यात्। यदेतच्युते असदपि उपलभ्यते इति उच्यते तदपि न किन्तु विद्यमाने तस्य प्रतीतेः विरोधः भवति। कदाचिदपि बाधा ननुभवाच्च कदाचित् बाधा अपि न दृश्यते। तो अनुमानेन सत्त्वनिश्चयात् अनुमाने तस्य तेषां तथा ज्ञानं भवति। तथा अचेतने अव्याप्तिः दारादिषु अतिव्याप्तिश्च। यह स्त्रीवाचकः शब्दः स स्त्रीलिङ्गः या पुंवाचकः शब्दः या पुल्लिङ्गः या नपुंसकवाचकः शब्दः स नपुंसकलिङ्गः। यदा एवं उच्यते तदापि न भवितुमर्हति। यथा दारा शब्दः स्त्रीवाचकः वर्तते नित्यपुल्लिङ्गः वर्तते। एवं आप शब्दः तर्हि नपुंसकस्य वाचकः किन्तु नित्यस्त्रीलिङ्गः वर्तते। एवं जन शब्दः तत्र पुमान् वाचको तत्र
पुल्लिङ्गः सन् तत्र स्त्रीवाचकः भवति, पुंवाचकः भवति, नपुंसकवाचकः भवति। एवं भूताः एते शब्दाः सन्ति यत्र प्रीति इति विरोधः तादृशः भवति, अतः अत्र तथा निश्चयः न कर्तुं शक्यते। अतः स्वकृतान्तः, स्वकृतान्त इति विषये वदति नागेशः, सांख्यमतावष्टम्भेन सुकृतान्तः, अर्थात् सांख्यानुसारम् अत्र क्रियते। तो सांख्यशास्त्रानुसारित्वं व्याकरणस्य अनेन तत्र ज्ञायते। लोके अन्यतन्त्रे च स्त्र्यादिशब्दाः स्तनकेशादिमत्सु रूढाः अपि। लोके, लोकव्यवहारे, अन्यतन्त्रे च, अन्यशास्त्रेषु तत्र स्त्री पुमान् नपुंसक इत्यादि ये शब्दाः वर्तन्ते, ते स्तनकेशादिमत्सु रूढाः वर्तन्ते। किन्तु अस्मत् शास्त्रे योगेन तैः संस्त्यान प्रसवौ उच्यते। अतएव अत्र उच्यते संस्त्यान प्रसवौ लिंगम आस्थेयौ सुकृतान्ततः। संस्त्यान प्रसवौ आस्थेयौ लिंगम, संस्थान प्रसवौ लिंगम आस्थेयौ, संस्थान प्रसवौ लिंगम आस्थेयौ। प्रश्नः भवति किमिदं संस्थानं किमिदं प्रसवम् इति, किमिदं संस्थान प्रसवौ इति अत्र प्रश्नः भवति। तो संस्थाने स्त्यायते डट् स्त्री सूते सब प्रसवे पुमान्। अत्र स्त्यायते, स्त्र्यायते, स्त्र्यायते इति स्त्री, सूते इति पुमान्, एवं रूपेण अत्र विज्ञाय। अत्र किं भवति, अत्र एवं अस्ति, अत्र एतस्मिन् विषये स्वरूपम् इत्थमस्ति यत् धातुः अस्ति, अत्र स्त्यै इति धातुः, स्त्यै इति धातोः अत्र ड्रट् प्रत्ययः भवति, तेन स्त्री इति शब्दः निष्पद्यते। कथयामि तावत्। अत्र धातुः वर्तते स्त्यै शब्द संघातयोः, शब्दे अर्थे संघाते अर्थे। तो अत्रापि तथैव वर्तते। अत्र स्त्यायति, स्त्यायति अस्यां गर्भः इति स्त्री, स्त्यायति अस्यां गर्भः इति स्त्री, एवं रूपेण अत्र विग्रहः भवति। अर्थात् स्त्यै इति धातोः अत्र यथा ड्रट् प्रत्ययः क्रियते तदा अत्र टित्वात् टेर् लोपे या इत्यस्य लोपे स्त्य इति तत्र स्त इति भवति, ड्रट् इत्यत्र रा भवति, स्त्र इति जायते, टित्वात् ङीपि कृते सति स्त्री इति शब्दः निष्पद्यते। एवं रूपेण अत्र स्त्री शब्दः भवति। एवं
तत्र सूते इति पुमान्, सूते इति पुमान् इत्यत्र ताते पुंस इति शब्दः भवति। डुम्सुन् प्रत्ययः अत्र भवति। डुम्सुन् प्रत्यय अत्र सति अत्र धातोः सूते इति पुमान् अत्र शुप्राणि प्रसवय इति धातोः अत्र डुम्सुन् प्रत्यय कृते सति अत्र पुमान् इति रूपं निष्पद्यते। इत्थम् अत्र विचारः जायते। अतएव अत्र भाष्यकारः विचारे संस्त्याने स्त्रायते डट् स्त्री सूते सप् प्रसवे पुमान् इति। अत्र संस्त्यान इत्यत्र एतस्मिन् विषये कयिटा कथयति संस्त्यान इति शब्दः भाव साधनत्वं दर्शयति। संस्त्यान यतोहि अत्र लिट् प्रत्ययः लुटि भावे भवति इति विचारे अत्र एवं वर्तते। भाव साधनं दर्शयति। सूते इति सु इत्येतस्य धातोः सप् भवति। सप् भवति सिप् इत्यस्य पकारः भवति इत्यर्थः। औणादिकः अत्र मसुन् प्रत्ययः ह्रस्वश्च बाहुलकात् तेन पुमान् इति शब्दः निष्पद्यते। अर्थात् सु इति धातोः सप् भवति तर्हि सु सप् इति जायते। तत्र सित् भवति सित्त्वस्य पकारः भवति। अत्र सु इत्यत्र यः सकारः तत्र पकारः आदेशः भवति तेन पुंस इति भवति। अनन्तरं औणादिकः मसुन् प्रत्यय तो मसुन् प्रत्ययः नित्वात् अत्र पुमस् इति रूपं जायते। एवं रूपेण अत्र एतस्य व्यवहारः भवति। इत्थं कैयटः एतस्य व्याख्यानं विदधाति। पातेर् डुम् सुन् इत्यादि व्याकरणान्तरेपि अत्र कथितं वर्तते। पाधातोः अत्र डुम्सुन् प्रत्ययः तेनापि पुंस इति शब्दः निष्पद्यते इत्यपि नागेशः एतस्य व्याख्यानं विदधाति। बाहुलकादिति सर्वान्वयि पातेर् डुम्सुन् इति व्याकरणान्तरेपि अनार्षं तत् किन्तु तत्र अनार्षम् इति कैयटः नागेशः सूचयति। भाष्यकारः एतस्य विषये समाधानं वदति। अधिकरण साधना लोके स्त्री अर्थात् तत्र यः प्रत्ययः ड्रट् प्रत्ययः स अधिकरणे भवति। स्त्यायति अस्यां गर्भः इति स्त्री। एवं कर्तृ साधनस्य पुमान् अत्र पुमान् यः वर्तते सूते इति पुमान् अत्र शुङ् प्राणि प्रसवे इति धातोः यथा अत्र उक्तम् अत्र सप् भवति। मसुन् प्रत्ययः औणादिकः भवति। सु इत्यत्र यः सकारः तस्य स्थाने पकारादेशः भवति तेन पुंस इति शब्दः निष्पद्यते। एवं रूपेण तत् समाहितम्। कर्तृ साधनस्य अयं पुमान् सूते इति पुमान् इति। इह पुनः उभयं भाव साधनम्। इह एतस्मिन् स्थले उभयं भाव साधनम् अर्थात् तत्र भाव साधनम् उभयम्। यत् सामान्य रूपेण लोके स्त्री प्रत्यय स्त्री शब्दः यः वर्तते स्त्यायति अस्यां गर्भः इति स्त्री एवं रूपेण वर्तते। स स्त्रीवाचकः शब्दः लोक प्रसिद्धः अर्थः वर्तते किन्तु सः अर्थः अत्र न भवितुमर्हति। एवं कर्तृसाधन सूते इति पुमान् अयमपि शब्दः पुमान् शब्दः यः वर्तते लोके सः यः तत्र प्राणि प्रसवं कर्तुम् अर्हति प्राणे स एव पुमान् भवितुम् अर्हति। सोऽपि अर्थः लोके प्रसिद्धः वर्तते किन्तु अत्र तत्र शब्देषु तादृशः लिङ्गः न भवितुम् अर्हति इति कृत्वा अत्र भाष्यकारः वदति इह पुनः उभयं भावसाधनं संस्त्यानं स्त्री प्रवृत्तिश्च पुमान्। संस्त्यानं संस्त्यानं नाम तिरोभावः संस्थाय तिरो भूयते इति संस्त्यानं। प्रवृत्तिः आविर्भावः आविर्भावः अत्र स्वरूपत्रयं तिरोभावः आविर्भावः साम्यावस्था एवं स्वरूपम् एतेषां वर्तते। संस्त्यानं संस्त्यानं
अत्र कयिटा भवति संस्थानं तिरोभावः प्रवृत्ति आविर्भावः साम्यावस्था स्थिति एताश्च अवस्था शब्दगोचराः एव इति अवसेयम्। एतस्य तात्पर्यं वदति अत्र नागेशः कथयति यद्यप्यवक्ष्यमाणे न्यायेन सर्वेषु पदार्थेषु एताः व्याप्ताः तथापि केनचित् शब्देन कस्यचित् एव प्रत्यायनम् इति शब्दगोचरा इत्यनेन उच्यते। शब्दगोचरा इत्यस्य एतावस्थाः शब्दगोचराः माने तिरोभावावस्था आविर्भावावस्था साम्यावस्था एताः शब्दगोचराः कथं भवन्ति। शब्दगोचरा इत्यस्य विषये शब्दजन्य प्रतीति विषयः शब्दगोचरा नाम शब्दजन्य प्रतीति विषयाः एताः वर्तन्ते अवस्थाः। एतस्मिन् विषये नागेशः तत्र सामान्येन व्याख्याति। सः कथयति यत् यद्यपि उक्तन्यायेन सर्वेषु पदार्थेषु एताः अवस्थाः व्याप्ताः वर्तन्ते तथापि केनचित् शब्देन कस्यचिदेव प्रत्यायनं सर्वत्र प्रत्यायनो न भवति। अतः शब्देन गोचरा इति शब्दगोचरा इत्युक्तं वर्तते। अत्र प्रश्नः भवति कस्य पुनः संस्थानं स्त्री कस्य वा प्रवृत्तिः पुमान् अत्र किं तेषां स्वरूपं स्यात्। उच्यते गुणानां संस्थानं स्त्री गुणानां प्रवृत्तिः पुमान्। गुणानां केषां गुणानां सत्वरजस्तमांसि गुणाः इति कैयटः भवति। गुणानां संस्थानम् अत्र गुणानां सत्वरजतमांसि गुणाः तत्परिणामरूपाश्च तदात्मका ये शब्दादयः पञ्चगुणाः वर्तन्ते। तत्संघातरूपं च घटादि भवति न तु तद्व्यतिरिक्तम् अवयव द्रव्यम् अस्ति सांख्यानाम् इति सिद्धान्तः। अर्थात् सांख्य शास्त्रे सर्वमपि वस्तुजातं त्रिगुणात्मकं वर्तते प्रकृतिजन्यत्वात्। यतो प्रकृति त्रिगुणात्मिका तत्सर्वमपि यद् वस्तुजातं वर्तते तत्परिणामभूतं वर्तते। परिणामभूतत्वात् सर्वं वस्तुजातं तत्र त्रिगुणात्मकं वर्तते। शब्दाः अपि तादृशाः एव। शब्दस्पर्शरूपरसगन्धाः एताः पञ्चतन्मात्राः तत्र महत्तत्वात् अहन्तत्वात् समुद्भूताः तस्य परिणामभूताः वर्तन्ते। अतः एतेपि तत्र त्रिगुणात्मकाः सन्ति। तो सत्वरजस्तमांसि गुणाः तत्परिणामरूपाश्च तदात्मका एव शब्दादयः पञ्चगुणाः तत् संघात रूपं च घटादि वर्तते न तो तद्व्यतिरिक्तम् अवयवी द्रव्यम् अस्ति इति सांख्यानां सिद्धान्तः। अत्र केषाम् इति प्रश्नः वर्तते। केषाम् इत्यस्य उत्तरविषये कैयटः कथयति सत्त्वादीनां अनारंभकार्याणां सूक्ष्मावस्थायिनां अप्रत्यक्षतः सद्व्यवहार अगोचरत्वात् प्रश्नः केषां गुणानां केषां गुणानाम् इति प्रश्नः भवति। केषाम् इत्यस्य तात्पर्यं सत्त्व रजः तमः इति सत्त्वादिगुणाः वर्तन्ते। तो सत्त्वादीनाम् अनारब्ध कार्याणाम् अनारब्ध येषां तत्र कार्यारंभः नैव जातः एवं भूताः सत्त्वादीये गुणाः वर्तन्ते। तथापि कथं भूताः ते गुणाः सूक्ष्मावस्थायिनः सूक्ष्मावस्थायां ते वर्तन्ते। तेषां प्रत्यक्षा एव न भवितुम् अर्हति अप्रत्यक्षत्वात्। अप्रत्यक्षत्वात् तर्हि किं स्यात् शब्द व्यवहार अगोचरत्वात्। शब्देन तेषां व्यवहारः तथा न भवितुम् अर्हति। अतः तेषां कथं तेषां गुणानां तत्र संस्थानं स्त्री प्रवृत्तिः पुमान् भवितुम् अर्हति।
अत्र किं प्रमाणं यथा भवान् कथयति गुणानां परमं रूपं न दृष्टिपथमृच्छति गुणानां यत् परमं रूपं स्वतन्त्रं यत् स्वरूपं वर्तते तद्दृष्टिपथे नैव आगच्छति इत्यर्थः अतएव केषाम् अतएव अस्माभिः यथा उक्तम् आसीत् शब्दस्पर्शरूपरसगन्धानाम् एताः पञ्चतन्मात्राः एव तत्र गुणशब्देन अत्र कथ्यन्ते अत्र गुणानां परमं रूपं न दृष्टिपथमृच्छति इति यद् वाक्यं वर्तते कैयटेन उपात्तमस्ति तस्मिन् विषये अत्र यद्व्याख्यानं तद्भवत्येव ततः पूर्वम् अत्र कश्चन विचारः वर्तते नागेशभट्टस्य भाष्ये तत्र या पंक्तिः कस्य पुनः संस्थान विस्तृति प्रवृत्तिर्वा पुमान् गुणानां केषां गुणानाम् इति रूपेण तत्र दत्तं वर्तते तस्मिन् विषये कस्य पुनः संस्थानम् इति विषये अत्र नागेशः वक्ति अत्र कस्य इति केषाम् इति कथनीयम् केषां शब्दानाम् इति एवं रूपेण अत्र कस्य इति एक वचनेन कथनं कथं वर्तते इति विषये अत्र कैयटः कथयति नागेशः कथयति जातौ एकवचनं कस्य इत्यत्र जातौ एकवचनं वर्तते एवं अत्र कैयटकथनं यद् वर्तते सत्त्वादीनाम् अनारम्भकार्यम् इति विषये सर्वस्य जगतः सुख दुःख मोहान्वयात् तत्कारणत्वेन सत्त्वादीनि परिकल्प्यन्ते सत्त्वगुणस्य फलं किं सुखम् रजोगुणस्य फलं किं दुःखम् तमोगुणस्य फलं किं मोहः अतः सुख दुःख मोहान्वयात् तत्कारणत्वेन के परिकल्प्यन्ते सत्त्वादीनि परिकल्प्यन्ते सत्त्वादीनाम् अत्र गणना भवति प्रकृतिः यतोहि त्रिगुणात्मिका वर्तते तो महत् शब्दवाच्य बुद्धि रूपेण एतत् रूपेण परिणमते प्रकृति महदंकारात्मना अहंकार से गंध रूप रस स्पर्श शब्दात्मक प्रपंच तन्मात्रा दशेन्द्रियाणि मनश्च एते सर्वे परिणाम स्वरूपाः सन्ति अहंकारस्य अतएव सत्त्वाद्यात्मकाः शब्दादयः पृथिव्यात्मना परिणमन्ते सत्त्वाद्यात्मक सत्त्वस्वरूप तत्र रजस्वरूपं तमस्वरूपं तत्र सत्त्वात्मकाः शब्दाः रजसात्मकाः शब्दाः तामसात्मकाः शब्दाः एते सर्वेपि शब्दाः नाम शब्दादयः शब्दस्पर्शरूपरसगन्धादयः पृथिव्यात्मना परिणमन्ते यथा शब्देन आकाशं स्पर्शेन वायुः रूपेण तत्र तेजः रसेन तत्र जलं गन्धेन पृथ्वी एवं रूपेण एतेषां परिणमनं भवति पृथिव्यात्मना परिणमन्ते तत्र पञ्चानां पृथ्वी चतुर्णाम् आपः त्रयाणां तेजः पञ्चानां पृथ्वी अर्थात पंच शब्दस्पर्श रूप रसगन्धा एते सर्वेपि गुणाः पृथ्व्यां वर्तन्ते पञ्चानां पृथ्वी चतुर्णाम् आपः शब्दस्पर्श रूप रस एते चत्वारः गुणाः जले भवन्ति शब्दस्पर्श रूप एते त्रयः गुणाः तेजः भवति तेजसि भवन्ति शब्दस्पर्शौ एतौ गुणौ वायौ भवन्ति शब्दात्मकः एकः एव गुणः तत्र आकाशे भवति एवं प्रकृति सर्वरूपा पुरुष भोगार्थः पुरुषस्य न प्रकृतिः वर्तते न च विकृतिः वर्तते केवल चैतन्य रूपः अपरिणामी
हृदः इति एवं सांख्यानां सिद्धान्तः वर्तते। यद्यपि प्रकृतिः अचेतना तथापि सा चेतनस्य पुरुषस्य भोगापवर्ग रूपम अर्थम साधयितुं तत्तद् दृष्टादि सहकारेण ईश्वरेण प्रवर्त्यते इति च तत्र शेश्वर सांख्य सिद्धान्तः वर्तते। एवं तत्संघात रूपम च इति यत् उक्तं वर्तते तस्मिन् विषये अत्र कथयति। यतो हि अत्र तत्संघात रूपम च घटादि एवं कैयटः वदति अत्र तस्य विषये उच्यते शब्दादि संघात रूपम एवं रूपेण व्याख्याति नागेशः न तु तद् व्यतिरिक्त अतएव अग्रे सर्वाश्च मूर्तयः एवमात्मिकाः इति भाष्यकारः अग्रे वदिष्यति। सांख्यानाम इति शेश्वर सांख्यानाम आचार्यस्य पतंजलेः यतो हि पतंजलिः शेश्वर सांख्यवादी वर्तते। गुण समूहो द्रव्यम इति पतंजलिः योग शास्त्र व्याख्यातम् वर्तते। अत्र यत् सूक्ष्मावस्थायिनाम् अप्रत्यक्षत्वात् इति कथनं वर्तते कैयटस्य तस्मिन् विषये नागेशः वदति प्रत्यक्ष सूक्ष्मावस्थायिनां प्रकृतिरूपाणाम् अप्रत्यक्षत्वात् इत्यस्य व्याख्यानं शब्दव्यवहारेति एवं रूपेण तत्र व्याख्यातम्। अग्रे वयं पश्यामः भाष्यग्रन्थं यतो हि तत्रैव सम्यक्तया प्रतीतिः जायते सिद्धान्तस्य। केषाम् इति यथा कैयटे ग्रन्थे नागेश ग्रन्थे व्याख्यातं केषाम् इति तत्र प्रश्नस्य समाधानमत्र वर्तते शब्दस्पर्शरूपरसगन्धानां सर्वाश्च पुनः मूर्तयः एवमात्मिकाः संज्ञानप्रसवगुणाः शब्दस्पर्शरूपरसगन्धवत्यः इत्येव एव तत्र प्रतीतिः भवति। यत्र अल्पीयांशः गुणाः तत्रावरः अवरतः त्रयः शब्दः स्पर्शः रूपमिति। अल्पीयांशः गुणाः तत्र त्रयः गुणाः भवन्ति शब्दः स्पर्शः रूपमिति। रसगन्धौ न सर्वत्र रसगन्धौ सर्वत्र न भवतः इत्यर्थः। अर्थात् यथा आकाशे रसगन्धौ न भवतः वायुरसगन्धौ न भवतः तेजसरसगन्धौ न भवतः किन्तु शब्दः स्पर्शः रूपम् एते तत्र भवन्ति तथा तेन रूपेण। अग्रे तत्र एतस्मिन् विषये विचारः भवति यत् प्रवृत्तिः खल्वपि नित्या प्रवृत्तिरपि तत्र नित्या भवति। न हि इह कश्चिदपि स्वस्मिन् आत्मन् मुहूर्तमपि अवतिष्ठते वर्धते वा यावदनेन भरितव्य अपायवान् उच्यते। प्रवृत्ति तत्र खल्वपि नित्या न हि इह कश्चिदपि स्वस्मिन् आत्मनि मुहूर्तमपि अवतिष्ठते। यतो हि तत्र याः अवस्थाः कथिताः वर्तन्ते जायते अवतिष्ठते वर्धते तत्र अपक्षीयते नश्यति एवं रूपेण अवस्थाः कथिताः वर्तन्ते। अतएव अत्र उच्यते न हि इह कश्चित् इह लोके कश्चिदपि यः मरणधर्मः वर्तते मनुष्यादयः सर्वेपि प्राणिनः स्वस्मिन् आत्मनि मुहूर्तमपि न अवतिष्ठन्ते अवतिष्ठते मुहूर्तमपि न अवतिष्ठते न वर्धते यावद् अनेन वर्धितव्यं तावद् वर्धते पुनः अपायेन वा युज्यते एवम् अत्र कथितं वर्तते। एतस्य विषये भर्तृहरिः सम्यक्तया प्रतिपादयति। प्रवृत्तिरिति सामान्यं लक्षणं तस्य कथ्यते आविर्भावः तिरोभावितिश्चेत्यथ भिद्यते प्रवृत्तिमन्तः सर्वेऽर्थाः त्रिशभिश्च प्रवृत्तिभिः सत्तं न वियुज्यन्ते
वाचश्चैवात्र संभवा यथा प्रवृत्तिर्धर्मार्थः स्थितिरूपेण गृह्यते अनुयातीव सोऽन्येषां प्रवृत्तिर्विश्वगाश्रयः तेनास्य चितिरूपं च चितिकालश्च भिद्यते तस्य स्वरूपभेदस्तु न कश्चिदपि विद्यते अचेतनेषु संक्रान्तं चैतन्यमिव दृश्यते प्रतिबिम्बकधर्मेण यत्तद्वाचो निबन्धनम्। किं तात्पर्यम् एतासां कारिकाणां चिन्तनीयं तावत् अस्माभिः। पुरुषः यतो हि अत्र अयं सर्वो विचारः तत्र सांख्यरीत्या वर्तते, अतएव कैयटः अपि एतस्य विषये स्वीयं विचारं प्रस्तौति। सर्वपदार्थव्यापित्वं पुंस्त्वादीनां विषये तत्र भवति प्रवृत्तिः खल्वपि नित्या न हि इह कश्चिदपि स्वस्मिन् आत्मनि तिष्ठति। स्वस्मिन् अर्थात् सत्त्वादीनाम् आविर्भावादिरूपः या प्रवृत्तिः या रूपः यः प्रवृत्ति शब्दवाच्यः नित्यः परिणामः वर्तते। पुरुषः यद्यपि अपरिणामी तथापि भोक्तृत्वात् परिणामस्वरूपं लभते। प्रवृत्तिरिति सामान्य लक्षणं तस्य पुरुषस्य विद्यते यतो हि आविर्भावः तिरोभावः इति स्थितिश्च एव रूपेण आविर्भावः भवति तिरोभावः भवति स्थितिर्भवति इति रूपत्रयं तस्य दृश्यते। प्रवृत्तिमन्तः सर्वैः परतः त्रिभिः प्रवृत्तिभिः सततं न वियुज्यन्ते। प्रवृत्तः सर्वेऽपि अर्थाः सर्वे विषयाः तिसृभिः प्रवृत्तिभिः आविर्भाव तिरोभाव स्थिति इति तिस्रः प्रवृत्तयः सन्ति। तो तिसृभिः प्रवृत्तिभिः सततं न वियुज्यन्ते, सततं निरन्तरं न वियुज्यन्ते तत्र प्रवृत्तिभिः तेषां तथा वियोगः तथा न भवति। वाचश्चैवात्र संभवः वाच परन्तु एतेषु पदार्थेषु वाचस्य वाचः अर्थात् शब्दस्य शब्दस्य व्यवहारः तथा भवति। यश्च अप्रवृत्तिधर्मार्थः चितिरूपेण गृह्यते। यश्च तत्र प्रवृत्तिधर्मार्थः यश्च अप्रवृत्तिधर्मार्थः चितिरूपेण केवल चैतन्य रूपेण गृह्यते। अप्रवृत्तिधर्मार्थः या वर्तते सः तत्र चितिरूपेण गृह्यते। अनुयातीव सोऽन्येषां प्रवृत्तिर्विश्वगादयः चितिरूपेण गृह्यते। गृह्यते केन गृह्यते? योगिभिः गृह्यते इत्यर्थः, सर्वैः न गृह्यते। अन्येषां तत्र भोग्यानां विश्वगाश्रयः सर्वपदार्थानुगतः यः सः तत्र विश्वगाश्रयः इति अत्र अन्येषां प्रवृत्तिः इति एव रूपेण अनुयातीव अर्थात् अनुगच्छतीव अर्थात वस्तुतः परिणाम भावेपि व्यवहारे भोग्य शबलितत्वेन तस्य ग्रहणं भवति। भोग्यनिष्ठ प्रवृत्त्यादिना सोऽपि लिंगादि मान एव इति अनुरूपेण ग्राह्यते। तेन अस्य चितिरूपं च चितिकालस्य विद्यते। एतस्य चितिरूपं चितिकालस्य यदा चिति वाले चेतन स्वरूपं चेतनकालश्च तेषां भिन्ना भिन्नः भवति। तस्य स्वरूपभेदः न कश्चिदपि विद्यते किन्तु अनयोः कश्चन स्वरूपभेदः स्वरूपतः अर्थात् स्वरूपभेदः नाम स्वरूपतः देशतः कालतः वा न कश्चित् भेदः तत्र विदितः भवति। अचेतनेषु संक्रान्तं चैतन्यमेव दृश्यते। एवं तत्र अचेतनेषु चैतन्यम् अचेतनेषु संक्रान्तमिव दृश्यते। चैतन्यं यद् वर्तते तच्चेतनेषु चैतन्यम् अचेतनेषु संक्रान्तम् इव दृश्यते। कथं भवति? प्रतिबिम्बकधर्मेण यत्तद् वाचो निबन्धनम्। प्रतिबिम्बकधर्मेण यथा प्रतिबिम्बिनि प्रतिबिम्बं दृश्यते। यथा दर्पणं भवति तत्र दर्पणे यत्र मुखादि दृश्यते न च तद् वस्तुतः तत्र अस्ति। मुखस्य दर्शनं भवति प्रतिबिम्बी भवति यस्य दर्शनं भवति तत्र प्रतिबिम्बं भवति। यत्र दर्पणे दृश्यते तत् प्रतिबिम्बं यस्मात् कारणात् प्रतिबिम्बे दृश्यते
तत्प्रतिबिंबी भवति प्रतिबिंबिनः एव दर्शनं प्रतिबिंबे भवति एव रूपेण यथा दर्पणे मुखादि गृह्यते न तद मुखं तत्र विद्यते तद्वत् चैतन्यमपि दर्पण तत्र दृश्यते सत्त्वादि गुणमयेषु जडेषु अंतःकरणादिषु सत्त्वधर्मः स्वच्छत्वाति विषयवशेन तत्र अविद्यमानमपि संक्रान्तमिव गृह्यते। एवं अत्र वर्तते। तो सामान्य गोत्वादिकं व्यक्तेः अव्यतिरिक्तत्वात् प्रवृत्तिधर्मः सश विषाणाद उत्तर पदार्थस्य सत्वा सद्भावात् तद्वारकः लिंग योगः इति सर्व पदार्थ व्यापिनी यम प्रवृत्ति अत्र स्वीक्रियते। एवं आविर्भाव तिरोभावान्तरालावस्था स्थिति उच्यते सा च नपुंसकत्वेन व्यवस्थाप्यते। स्त्रीत्वं स्त्रीता पुंस्त्वं संस्त्यानादिर्वृत्ति लक्षण लिंग योगः अर्थात संस्त्यानादि माध्यमेन अत्र ज्ञानं भवति। एवं रूपेण अत्र विचारः कश्चन वर्तते अग्रे विचारः भवति यस्य विषये वयम् आगामिनि दिने चिन्तयामः। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारत।